संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम विधि लिंग लकार का अभ्यास कर रहे थे। इस पाठ में उसी के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनपाठे पठ लिख इत्यादि धातूनां लिङ्लकाररूपाणि कानि भवन्ति, तेषां प्रयोगः कथं करणीयः इत्यपि ज्ञातवन्तः। केषाञ्चित् धातूनां रूपाणि किञ्चित् विशिष्टानि भवन्ति। तानि रूपाणि कानि इति अस्मिन् अवसरे जानीमः। कृ धातोः विधिलिङ् रूपाणि अत्र सन्ति। अहं तानि पठामि। कुर्यात्, कुर्यातां, कुर्युः, कुर्याः, कुर्यातं, कुर्यात्, कुर्यां, कुर्याव, कुर्याम। इदानीं भवन्तः वदन्तु। कुर्यात्, कुर्यातां, कुर्युः, कुर्याः, कुर्यातं, कुर्यात्, कुर्यां, कुर्याव, कुर्याम। समीचीनम्। ज्ञा धातोः प्रथमपुरुष एकवचनरूपम् अहं वदामि। अनन्तरं भवन्तः एतानि सर्वाणि रूपाणि अपि वदन्तु। यथा जानीयात्। वदन्तु। जानीयात्, जानीयातां, जानीयुः, जानीयात्, जानीयातं, जानीयात्, जानीयां, जानीयाव, जानीयाम। एतेन क्रमेण दा धातोः रूपाणि वदन्तु। दद्यात्, दद्यात्, दद्यातां, दद्युः, दद्याः, दद्यातं, दद्यात्, दद्याः, दद्यातं, दद्यात्। वदन्तु। दद्याः, दद्यातं, दद्यात्, दद्यां, दद्याव, दद्याम। समीचीनं। भवन्तः सम्यक् रूपाणि जानन्ति। एतेषां वाक्ये प्रयोगः कथम् इति इदानीं पश्यामः। अहं तानि वाक्यानि वदामि। भवान् सत्कार्यं कुर्यात्, भवन्तौ सत्कार्यं कुर्याताम्, भवन्तः सत्कार्यं कुर्युः, त्वं देशसेवां कुर्याः, युवां देशसेवां कुर्यातम्, यूयं देशसेवां कुर्यात्, अहं संस्कृतसेवां कुर्याम्, आवां संस्कृतसेवां कुर्याव, वयं संस्कृतसेवां कुर्याम। वयं किं कुर्याम? वयं संस्कृतसेवां कुर्याम।
ज्ञ और दा, इन तीनों धातुओं के सभी रूप आपने सुना। उनको वाक्य में प्रयोग कैसे करना यह भी आपने देखा। इदानीं भवन्तः पाठितस्य विधिलिङ्गलकारस्य यत्किमपि रूपम् उपयुज्य वाक्यानि वदन्तु। भवान् वदतु। अहं विद्यादानं कुर्याम्। उत्तमम्। धनिकः दानं दद्यात्। भवन्तौ संस्कृतवार्तां श्रूयाताम्। त्वं प्रतिदिनं स्नानं कुर्यात्। उत्तमम्। यूयं समयपालनं कुर्यात्। आवाम् अभ्यासं कुर्याव। पंडितः शास्त्राभ्यासं कुर्यात्। वयं निर्धनेभ्यः धनं दद्यामः। दद्याम। वयं निर्धनेभ्यः धनं दद्यामः। छात्राः विद्याभ्यासं कुर्युः। यूयं वार्तां जानीयात्। भवती नूतनवस्त्रं क्रीणीयात्। उत्तमम्। भवन्तः असत्कार्यं न कुर्युः। इदानीम् अन्यविध अभ्यासं कुर्मः। अत्र लट्लकारक्रियापदानि प्रयुक्तानि सन्ति। भवन्तः विधिलिङ्गरूपे परिवर्त्य एतानि वाक्यानि पुनः वदन्तु। यथा सेविका गृहं मार्जयति। सेविका गृहं मार्जयेत्। वदन्तु। सेविका गृहं मार्जयेत्। छात्रौ विषयं जानीतः। छात्रौ विषयं जानीयाताम्। आवां शाटिकां क्रीणीवः। आवां शाटिकां क्रीणीयाव। त्वं दुर्गुणं त्यजसि। त्वं दुर्गुणं त्यजेः। शिष्याः प्रश्नं पृच्छन्ति। शिष्याः प्रश्नं पृच्छेयुः। एषा गातुं शक्नोति। एषा गातुं शक्नुयात्। यूयं समाचारं शृणुथ। यूयं समाचारं शृणुयात्। वयं फलानि नयामः। वयं फलानि नयेम। अहं दृश्यं पश्यामि। अहं दृश्यं पश्येयम्। गृहिणी जलं सिञ्चति। गृहिणी जलं सिञ्चयेत्। भगिनी धनं नयति। भगिनी धनं नयेत्। युवां दुग्धं पिबतः। युवां दुग्धं पिबेतम्। युवां दुग्धं पिबेतम्। अब तक आपने जो अभ्यास देखा उसमें दूसरे कई धातुओं का भी प्रयोग किया गया है। इदानीं नूतन अभ्यासं कुर्मः। अहं लिङ्लकारस्य एकवचने वाक्यं वदामि। एषः गणः द्विवचने रूपं परिवर्त्य वाक्यं वदतु। सः गणः बहुवचने तानि वाक्यानि वदन्तु। यथा सः सङ्गीतं शृणुयात् इति अहं वदामि। एषः गणः तौ सङ्गीतं शृणुयाताम् इति वदतु। सः गणः ते सङ्गीतं शृणुयुः इति वदतु। सः सत्कार्यं कुर्यात्। सत्कार्यं कुर्याताम्। सत्कार्यं कुर्याताम्। ते सत्कार्यं कुर्युः। वृद्धः
दण्डं गृह्णीयात् वृद्धौ दण्डं गृह्णीयाताम् वृद्धौ दण्डं गृह्णीयाताम् वृद्धाः दण्डं गृह्णीयुः सः विषयं जानीयात् तौ विषयं जानीयाताम् ते विषयं जानीयुः शिशुः रुद्यात् शिशुः रुद्याताम् शिशवः रुद्युः सा गातुं शक्नुयात् ते गातुं शक्नुयाताम् ताः गातुं शक्नुयुः मित्रं फलं क्रीणीयात् मित्रे फलं क्रीणीयाताम् मित्राणि फलं क्रीणीयुः समीचीनं समीचीनं भवतां लिङ्लकारस्य विषये ज्ञानम् अत्यधिकम् अस्ति। विधिलिंग लकार रूपों का एक वचन, द्विवचन और बहुवचन में परिवर्तन का अभ्यास अभी तक आपने देखा। इदानीं भवन्तः परस्परं विधिलिङ् लकार रूपं प्रयुज्य वाक्यानि वदन्तु। त्वं दन्तं प्रदर्शयेः त्वं पलायनं न कुर्याः भवान् नूतनं दूरदर्शनं स्वीकुर्यात् भवान् नूतनं यानं क्रीणीयात् त्वं संस्कृतवार्तां शृणुयुः त्वं संस्कृतवार्तां शृणुयाः त्वं संस्कृतवार्तां शृणुयाः त्वं दूरदर्शने संस्कृतवार्तां पश्येत् त्वं गृहपाठं कुर्याः भवती पुस्तकं दद्यात् त्वं गीतं गायेः भवती नृत्यं कुर्यात् भवती विद्यालयतः पुस्तकम् आनयेत् इदानीम् अन्यमेकम् अभ्यासं कुर्मः। विद्यालयस्य वार्षिकोत्सवः भविष्यति इति चिन्तयन्तु। भवत्सु एकैकः अपि आत्मानं शिक्षकं मत्वा एकः अन्यम् उद्दिश्य तद् कुर्यात् एतद् कुर्यात् इति आदिशतु। यथा रमेश, भवान् सभायाः अलङ्कारं कुर्यात्। लते, भवती मालां रचयेत्। भवान् वदतु। श्रद्धे, त्वं नृत्यं कुर्याः। प्रज्वल, त्वं भीमस्य पात्रं कुर्याः। त्वं मम गदां गृह्णीयाः। समीचीनम्। विश्वनाथ, भवान् गीतं गायेत्। भवान् गीतं गायेत्। वदतु। विश्वनाथ, भवान् गीतं गायेत्। प्रसाद, भवान् अतिथिव्यवस्थां पश्येत्। पल्लवी, भवती रङ्गवल्लीं लिखेत्। गणेश, भवान् स्तम्भम् आरोह्य तोरणबन्धनं कुर्यात्। समीचीनम्। रचने भवती एकपात्राभिनयं कुर्यात्। अनिल, त्वं हास्यकणिकां वदेः। सुनील, भवान् सभागृहस्य व्यवस्थां सम्यक् कुर्यात्। रचने त्वं धन्यवादं वदेः। मनोहर, भवान् भोजनव्यवस्थां कुर्यात्। विधिलिंग लकार का प्रयोग करके आज्ञार्थक वाक्य कैसे बनाना, यह भी अभी तक आपने देखा। इदानीम् अन्यस्य एकस्य धातोः रूपाणि कथं भवन्ति इति पश्यामः। असधातोः लिङ् रूपाणि लिखामि।
एवं रूपाणि भवन्ति। अहम् इदानीं कानिचन वाक्यानि वदामि। यथा सः विवेकी स्यात्, छात्राः बुद्धिमन्तः स्युः, त्वं धीरः स्याः, यूयं विनीताः स्यात्, अहं बुद्धिमती स्याम, वयं चतुराः स्याम। एतेन क्रमेण वाक्यानि रचयितुं शक्नुमः। मैं समझती हूँ कि अभी तक आपने विधिलिंग लकार के बारे में सारी जानकारी प्राप्त की है। वयमिदानीम् एकं सुभाषितं शृणुमः, यत्र विधिलिंग लकारस्य एव रूपाणि प्रयुक्तानि सन्ति। लालयेत् पञ्चवर्षाणि 10 वर्षाणि ताडयेत्, लालयेत् पञ्चवर्षाणि 10 वर्षाणि ताडयेत्, प्राप्ते तु 16 वर्षे, प्राप्ते तु 16 वर्षे, पुत्रे मित्रवदाचरेत्, पुत्रे मित्रवदाचरेत्, लालयेत् पञ्चवर्षाणि 10 वर्षाणि ताडयेत्, प्राप्ते तु 16 वर्षे, पुत्रे मित्रवदाचरेत्, पुत्रे मित्रवदाचरेत्, अस्मिन् सुभाषिते अपत्यस्य पोषणविषये वर्णितम् अस्ति। 5 वर्षाणि यावत् पुत्रस्य लालनं कुर्यात्, प्रीतिं प्रदर्शयेत्, ततः 10 वर्षाणि यावत् दण्डयेत्। तन्नाम सः समीचीनं व्यवहारं यथा कुर्यात् तथा शिक्षणं दद्यात्, अपेक्षायां सत्यां तस्य दण्डनमपि कुर्यात्। किन्तु यदा सः 16 वर्षीयः भवति तदनन्तरं तु तेन सह मित्रवत् आचरणं कुर्यात्। तन्नाम मित्रेण सह यथा व्यवहारः भवति तथा व्यवहारः करणीयः। इस सुभाषित में यह वर्णित किया गया है कि पुत्र के साथ कैसे व्यवहार करना। पहले 5 साल तक बहुत प्यार से पुत्र का लालन करना चाहिए। उसके बाद 10 साल तक उस पर दंड प्रयोग करना चाहिए, लेकिन वह जब 16 वर्ष का होगा उसके बाद उसके साथ कैसे व्यवहार करना, जैसे एक मित्र के साथ किया जाता है। इस सुभाषित में विधिलिंग लकार का रूपों का प्रयोग किया गया है, यह भी आपने जान लिया होगा। अहमिदानीम् एकां कथां वदामि। कस्मिंश्चित् ग्रामे गुरुनानकः प्रवचनं कुर्वन् आसीत्। सर्वत्र प्रशान्तं वातावरणम्, अनेके भक्ताः सम्मिलिताः आसन्। सर्वे अपि गुरुनानकस्य प्रवचनम् अत्यन्तं श्रद्धया शृण्वन्ति स्म। मध्ये गुरुनानकः पातुं जलम् आवश्यकम् इति उक्तवान्। तदा सर्वेपि शिष्याः जलम् आनेतुं धावितवन्तः। परन्तु मध्ये उपविष्टः कश्चन तरुणः भक्तः
चषकमितं जलम् आनीतवान्। जलदानसमये युवकस्य गुरुनानकस्य च हस्तस्पर्शः अभवत्। तदा गुरुः, भोः, भवतः हस्तः मृदुः अस्ति, किं कारणम् इति पृष्टवान्। तदा युवकः उक्तवान् यत् मम जीवने एवं जलदानस्य अवसरः कदापि मया न प्राप्तः एव। तदा गुरुः पृष्टवान्, भोः, किमर्थम् एवं वदति इति। युवकः उक्तवान्, मम गृहे अनेके सेवकाः सन्ति। अहं कस्यचित् धनिकस्य पुत्रः अस्मि। अतः मम कार्यकरणस्य अवसरः एव न भवति इति। तदा गुरुनानकः जलम् अपीत्वा एव चषकम् अधः स्थापितवान्। युवकः एतद् दृष्ट्वा उक्तवान्, स्वामिन्, अहं कस्मै अपि एतावत् पर्यन्तं जलं मम हस्तात् न दत्तवान्। इदानीं कृपया अवश्यं पिबतु इति। यः जनसेवा एव जनार्दनसेवा इति भावेन सेवां न करोति, तस्य हस्तः अपवित्रः भवति। अतः अस्माभिः अवश्यं जनसेवा करणीया एव। यत्किमपि कार्यं करणीयम् एव इति गुरुनानकः उक्तवान्। गुरुनानकस्य वचनं श्रुतवतः युवकस्य नेत्राभ्याम् अश्रूणि आगतानि। सः लज्जया तं गुरुनानकं नमस्कृतवान्, गतवान् च। तत्पश्चात् सः युवकः परिश्रमेण कार्यं कर्तुम् आरब्धवान्। विविधेषु सेवाकार्येषु आत्मानं व्यापृतवान् च। कथायाः अर्थम् अवगतवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए